गङ्गातरङ्गरमणीयजटाकलापं गौरीनिरन्तरविभूषितवामभागं नारायणप्रियमनङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। श्रीगणेशाय नमः, श्रीसरस्वत्यै नमः, श्रीवेदपुरुषाय नमः। हरिः ओं। गणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भदमा तुमजासि गर्भदम्मा गायत्री तिष्ठुप् जगति नुष्टुप् पङ्क्त्याशः बृहत् श्रीः ककुप्सूचिभिः शम्यन्दुद्वा द्विपदाजाश्च कटपदाः विच्छन्दाजाश्च संछन्दाः सूचिभिः शम्यन्दुद्वा सहस्तोमाः सहसन्दस आवृतः सप्रमार्घ्यः सप्तदैव्याः पूर्वेखां पन्थामनुदृश्य धीरा अन्वालेभिरेडथयो नरस्मिन्ना ओं जज्जाग्रतो दूरमुदैति दैवन्तदुसुप्तश तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकन्तन्मे मनः शिवशङ्कल्मस्तु। येन कर्माण्य पशोमनीषिणो जत्ने क्रीडमन्ति विदधे कुदीराः जतपूर्वं जचमन्तः प्रजानन्तर्मे मनः शिवशङ्कल्मस्तु। जतप्रतिनानमुच्चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु जसमान्नरिति किञ्चन कर्मकृते तन्मे मनः शिवशङ्कल्मस्तु। येनेदं भूतं भुवनं भविगतपरिगृहीतममृतेन सर्वं माजेन जगन्तायते सप्तहोता तन्मे मनः शिवशङ्कल्मस्तु। यस्मिन् ऋषः सामजनुगुंफेऽस्मिन् प्रतिष्ठिता रथनाभाभिवाराः यस्मिन् सर्वमूतं प्रजानां तन्मे मनः शिवशङ्कल्मस्तु। सुखारथिरथवान्यवजन्मनुख्यान्नेनीयते भीसुरभिर्वाजिनी इव हरत्प्रतिष्ठं जदजिरञ्जविष्टं तन्मे मनः शिवशङ्कल्मस्तु। हरिः ओं। सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्र